आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवद् वदति तथैव चान्यः। आश्चर्यवद् वदति तथैव चान्यः। आश्चर्यवद् वदति तथैव चान्यः। आश्चर्यवद् वदति तथैव चान्यः। आश्चर्यवत् पश्यति कश्चिदेनम्। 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 आश्चर्यवद् वदति तथैव चान्यः। आश्चर्यवच्चैनमन्यः शृणोति। आश्चर्यवच्चैनमन्यः शृणोति। आश्चर्यवच्चैनमन्यः शृणोति। आश्चर्यवच्चैनमन्यः शृणोति। श्रुत्वाप्येनं वेद न चैव कश्चित्। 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 आश्चर्यवश्चैनमन्यः शृणोति। श्रुत्वाप्येनं वेद न चैव कश्चित्। आश्चर्यवच्चैनमन्यः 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 शृणोति। श्रुत्वाप्येनं वेद न चैव कश्चित्। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवद् वदति तथैव चान्यः। आश्चर्यवच्चैनमन्यः शृणोति। श्रुत्वाप्येनं वेद न चैव कश्चित्। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवद् वदति तथैव चान्यः। आश्चर्यवच्चैनमन्यः शृणोति। श्रुत्वाप्येनं वेद न चैव कश्चित्।